ब्रह्मपुराणम अथ पंचषष्टितमोध्याय कृष्णनाश कृष्णस्नान महात्म्यवर्णन मुनय ऊचु कस्मिन् काले भवेत् स्नानं कृष्णस्य कमलोद्भव विधिना केन तद्ब्रूहि ततो विधि विदाम्बरः ब्रह्मोवाच शृणुध्व मुनय स्नानं कृष्णस्य भवतो मम रामस्य च सुभद्रायाः पुण्यं सर्वाघनाशनं मासि ज्येष्ठे च सम्प्राप्ते नक्षत्रे चन्द्रदैवते पौर्णमास्यां तदा स्नानं सर्वकालं हरेर्द्विजः सर्वतीर्थमयः कूपस्तत्रास्ति निर्मलः शुचिः तदा भोगवती तत्र प्रत्यक्षा भवति द्विजः तस्मात् ज्येष्ठ्यां समुद्रित्य हैमाढ्यैः कलशैर्जलं कृष्णरामाभिषेक एकार्थं सुभद्रायाश्च भोद्विजः कृत्वा सुशोभनं मञ्चं पताकाभिरलङ्कृतं सुदृढं सुखसञ्चारं वस्त्रैः पुष्पैरलङ्कृतं विस्तीर्णं धूपितं धूपैः स्नानार्थं रामकृष्णयोः शीतवस्त्रपरिच्छन्नं मुक्ताहारावलम्बितं तत्र नानाविधे विधैर्वाद्यैः कृष्णं नीलाम्बरं द्विजः मध्ये सुभद्रां च आस्थाप्य जय मङ्गलनिःस्वनैः ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चान्यैश्च जातिभिः अनेकशतसहस्रैर्वृतं स्त्रीपुरुषैर्द्विजः गृहस्था स्नातकाशैव यतयो ब्रह्मचारिणः स्नापयन्ति तदा कृष्णं मञ्चस्थं सहलायुधं तथा समस्ततीर्थानि पूर्वोक्तानि द्विजोत्तमः शोदकैः पुष्पमित्रैश्च स्नापयन्ति पृथग् पृथग् पश्चात्पट असङ्खाद्यैर्भेरीमुरजनिस्वनैः काहलैस्तालशब्दैश्च मृदङ्गैर्झरैस्तथा अन्यैश्च विविधैर्वादिर्घण्टास्वनविभूषितैः स्त्रीणां मङ्गलशब्दैश्च स्तुतिशब्दैर्मनोहरैः जयशब्दैस्तथा स्तोत्रैः वीणा वेणुनादितैः श्रूयते सुमहान् शब्दः सागरस्यैव गर्जतः मुनीनां वेदशब्देन मन्त्रशब्दैस्तथा परैः नानास्तोत्ररवैः पुण्यैः साम शब्दोपबृभितैः यतिभिः स्नातकैश्चैव गृहस्थैर्ब्रह्मचारिभिः स्नानकाले सुरश्रेष्ठ स्तुवन्ति परया मुदा श्यामैर्वैश्या जनैश्चैव कूचभारावनामिभिः पीतरक्ताम्बराभिश्च माल्यदामा वनामिभिः सरत्नकुण्डलैर्दिव्यैः सुवर्णस्तवकान्तैः चामरैरत्नदण्डैश्च विजेते रामकेशवो यक्ष विद्याधरैः सिद्धैः किन्नरैश्चाप्सर्वगणैः परिवार्यम्बर अगतैर्देवगन्धर्वचारणैः आदित्यापशवरुद्राश्चाद्याभिषेमगणा लोकपालस्तथा चान्ये स्तुवन्ति पुरुषोत्तमम् नमस्ते देवदेवेश पुराण पुरुषोत्तम सर्वस्थित्यन्तकृतेव लोकनाथ जगत्पते त्रैलोक्यधारिणं देवं ब्रह्मण्यं मोक्षकारणं तं नमस्यामो हे भक्त्या सर्वकामफलप्रदं स्तुत्वैवं विबुधः कृष्णं रामं चैव महाबलं सुभद्रां च मुनिश्रेष्ठस्तदा काशी व्यवस्थितः गायन्ति देवगन्धर्वा नृत्यन्त्यवसरसस्तथा देवतुर्याणि वाद्यन्तवातावान्ति सुशीतलः पुष्पमिश्रं तदा मेघः वर्षन्त्याकाशगोचरः जयशब्दं च कुर्वन्ति मुनयः शितचारिणः शक्राद्याविबुधाः सर्वं ऋषयः पितरस्तथा प्रजानापतयो नाग ये चाण्डि स्वर्गवासिनः ततो मङ्गलसंभारैर्विधिमन्त्र पुरस्कृतम् अभिषेचनिकं द्रव्यं गृहीत्वा देवतागणः इन्द्रो विष्णुर्महावीर्यः सूर्यः चन्द्रमसौ तथा धाता चैव विधाता च तथा चैवानिलानलौ पूषा भगोर्यमा त्वष्टा अंशनैव विवस्वता पत्नीभ्यां सहितो धीमान् मित्रेण वरुणेन च रुद्रैर्वसुभिरादित्यैरश्विभ्यां च वृत्तः प्रभो विश्वैर्देवैर्मरुद्भिश्च साध्यैश्च पितृभिः सह गन्धर्वैरक्षरोभिश्च यक्षराक्षसपन्नगैः देवर्षिभिरसङ्ख्येयैस्तथा ब्रह्मर्षिभिर्वरैः वैखानशैर्बालखिलैर्वाहारैर्मरीचिवैः भृगुभिश्चाङ्गिरोभिश्च सर्वविद्याश्वनिष्ठितैः सर्वविद्याधरैः पुण्यैर्योगसिद्धिभिरापितः पितामहः पुलस्त्यस्य पुलः स महातपः अङ्गिराकशिपोः त्रिश्च मरीचिर्भृगुरेव च कर्तुरहरः प्रचेताश्च मनुदक्षस्तथैव च ऋतवश्च ग्रहस्यैव ज्योतिंषि च दिव्योत्तमः मूर्तिमत्यस्य सरितो देवास्यैव सनातना समुद्राश्च हृदा हृदाश्चैव तीर्थानि विविधानि च पृथिवी द्यौर्दिशैव पादपाश्च द्विजोत्तमः अदितिर्देव माता च ह्रीः श्रीः स्वाहा सरस्वती उमा शची श्रीनिवाली तथा चानुमतिः कुहो राका च धृषणा चैव पत्न्यस्तान्यदिवौ कसां हिमवांसैव विन्ध्यश्च मेरुश्चानेकशृङ्गवान् ऐरावतः सानुचरः कलाकाष्ठा तथैव च मासार्धं मासर्तवस्त मासार्धं मासर्तवस्तथा रात्र्यहनिशमः उच्चैश्रवाहय श्रेष्ठो नागराजश्च वामनः अरुणो अरुणो गरुडश्चैव वृक्षाश्चौषधिभिः धर्मस्य भगवान् देवः समाजगुरुः सङ्गतः कालो यमस्य मृत्युश्च यमस्यान्तराशये बहुलत्वा च नोक्ता ये
विविधा देवतागण ते देवस्याभिषेकार्थं समायान्ति ततस्ततः गृहीत्वा ते तदभिप्रः सर्वे देवा दिवौकसः आभिषेचनिकं द्रव्यं मङ्गलानि च सर्वशः दिवसंवारसं युक्त हि कलशहि काञ्चनैर्विजः सारस्वतीभिः पुण्याभिर्दिव्यतो याभिरेव च त्वयेनाकाशगङ्गायाः कृष्णं रामेण सङ्गतं सपुष्पैः काञ्चनैः कुम्भैः स्नापयन्त्यव निःस्थिताः सञ्चरन्ति विमानानि देवानां मरे तथा उच्चा वचानि दिव्यानि कामगानि स्थिराणि च दिव्यरत्नविचित्राणि सेवितान्य सर्वगणैः पिङ्गितैर्वाद्यैः पताकाभिः शोभितानि समन्ततः एवं तदा मुनि श्रेष्ठः कृष्णं रामेण सङ्गतं स्नापयित्वा सुभद्रां च संस्तुवन्ति मुदान्विताः जय जय लोकपाल भक्तरक्षक जय जय प्रणतवत्सल जय जय भूतचरण जय जयादिदेव बहुकारण जय जय वासुदेव जय जयासुरसंहरण जय जय दिव्यमीना दिव्यमीना जय जय त्रिदशवर जय जय जलधीशयन जय जय योगीवर जय जय सूर्यनेत्र जय जय देवराज जय जय कैटभारी जय जय वेदवर जय जय कूर्मरूप जय जय यज्ञवर जय जय कमलनाभ जय जय शैलचर जय जय योग साईंद्र जय वेगधर जय जय विश्वमूर्ति जय जय चक्रधर जय जय भूतनाथ जय जय धरणीधर जय जय शेष साईंद्र जय पीतवासो जय जय सोमग जय जय योग योगवास जय जय दहन भक्त जय जय धर्मवाह धर्मवास जय जय गुण निधान जय जय श्रीनिवास जय जय गरुड़ गमन जय जय सुख निवास जय जय धर्म केतु जय जय महीनिवास जय जय गहन चरित्र जय जय योगी गम्य जय जय मख निवास जय जय वेद वेद जय शांतिकर जय जय योगी चिंत्य जय जय पुष्टिकर जय जय ज्ञानमूर्ति जय जय कमलाकार जय जय भाववेद जय जय मुक्तिकर जय जय विमल देह जय जय सत्यनिलय जय जय गुण समृद्ध जय जय यज्ञकर जय जय गुणविहीन जय जय मोक्षकर जय जय भूषरण जय जय कांतियुत जय जय लोकशरण जय जय लक्ष्मीयुत जय जय पंकजाक्ष जय जय सृष्टिकर जय जय योगयुत जय जयातसी कुसुम श्याम देह जय जय समुद्राविष्ट देह जय जय लक्ष्मी पंकज सरचरण जय जय भक्तवश जय जय लोककांत जय जय पराम शांत परम शांत जय जय परम सागर जय जय परम सार जय जय चक्रधर जय जय भोगयुत जय जय नीलांबर जय जय शांतिकर जय जय मोक्षकर जय जय कलुषहर जय कृष्ण जगन्नाथ जय शंकरषणानुज जय पद्मपलाशाक्ष जय वंशाफलप्रद जय मालावृतोरस्क जय चक्रगदाधर जय पद्मालय आकांत जय विष्णु नमोस्तु ते ब्रह्मवाच एवं स्तुत्वा सदा एवं स्तुत्वा तदा देवा शक्राद्या हृष्टमानसा सिद्धचारण संघास ये चाने स्वर्गवासिन मुनयो बाल मुनयो मुनयो बालखिल्यास कृष्णं रामेण संगतं सुभद्रां च मुनि श्रेष्ठा प्रणिपत्यांबरे स्थिता दृष्ट्वा स्तुत्वा नमस्कृत्वा तदार्थे त्रिदिवौकसः कृष्णं रामं सुभद्रां च यान्ति सोमसुम निवेशनं संचरन्ति विमानानि देवानामम्बरे तदा उच्चा वचानि दिव्यानि कामगानि स्थिराणि च दिव्यरत्नविचित्राणि सेवितान्यः सर्वगणैः गीतैर्वाद्यैः पताकाभिः शोभितानि समन्ततः तस्मिन् काले तु ये मर्त्यः पश्यन्ति पुरुषोत्तमं बलभद्रं सुभद्रां च ते यान्ति परमव्ययं सुभद्रा रामसहितं मञ्चस्थं पुरुषोत्तमं दृष्ट्वा निरामयं स्थानं यान्ति नास्त्यत्र संशयः कपिला शतदानेन यत्फलं पुष्करे स्मृतं तत्फलं कृष्णमालोक्य मञ्चस्थं सहलायुधं सुभद्रां च मुनिश्रेष्ठा प्राप्नोति सुभकिन्नरकिन्नरः कन्या शतप्रदानेन यत्फलं समुदाहृतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नरः सुवर्णशतनिष्काणं दानेन यत्फलं स्मृतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नरः गोसहस्रप्रदानेन यत्फलं परिकीर्तितं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नरः भूमिदानेन विधिवत् यत्फलं समुदाहृतम् तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नरः यत्फलं चान्ददानेन अर्घातिथ्येन कीर्तितं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नरः कृभ्रुविश्वोत्सर्गेण विधिवत् यत्फलं समुदाहृतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नरः
यफलं तु यदानेन ग्रीष्मे बान्यत्र कीर्तितं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर तिलधेनु प्रधानेन यफलं सम्प्रकीर्तितं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर गजास्वरथदानेन यफलं समुदायतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर सुवर्णशृङ्गीदानेन यफलं समुदायतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर जलधेनु प्रधानेन यफलं समुदायतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर दानेन घृतधेनुश्च फलं यत् समुदायतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर चान्द्रायणेन चीरणेन यत्फलं समुदाहृतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर मासोपवासैर्विधिवद् यत्फलं समुदाहृतं तत्फलं कृष्णमालोक्य मञ्चस्थं लभते नर अथ किं बहुनोक्तेन भाषितेन पुनः पुनः तस्य देवस्य महात्म्यं मञ्चस्थास्यति ज्योत्तमः यत्फलं सर्वतीर्थेषु व्रतैर्दानस्य कीर्तितं तत्फलं कृष्णमालोक्य मञ्चस्थं सहलायुधं सुभद्राञ्च मुनिश्रेष्ठः प्राप्नोति सुवकृन्नरः तस्मात् नरोऽथवा नारी पश्येत्तं पुरुषोत्तमं तथा समस्त तीर्थानां लभेत् स्नानादिकं फलं स्नानशेषेण कृष्णस्य त्वयेनात्मा विशिच्यते वन्द्यामृत प्रजा आयातु दुर्भगाग्रहपीडिता राक्षसाद्यैर्गृहीता वा तथा रोगैश्च संहताः सद्यस्थाः स्नानशेषेण उदकेन विशेषिताः प्राप्नुवन्ति सितान् कामान् यान् वा प्राप्नुवन्ति सितान् कामान् न्यान्यान् वाञ्छन्ति चेप्सितान् पुत्रार्थिनी लभेत् पुत्रान् सौभाग्यं च सुखार्थिनी रोगात्मुचिते रोगात् धनं च धनकाङ्क्षिणी पुण्यानि यानि त्वयानि तिष्ठन्ति धरणीतले तानि स्नानावशेषस्य कलां नारन्ति षोडशं तस्मात् स्नानावशेषं यत् कृष्णस्य सलिलं द्विजः तेनाविषिञ्चेत् गात्राणि सर्वकामप्रदं हितल स्नातं पश्यन्ति ये कृष्णं व्रजन्तं दक्षिणामुखं ब्रह्महत्यादिभिः पापैर्मुच्यन्ते हे तेन संशयः शास्त्रेषु यत्फलं प्रोक्तं पृथिव्या स्त्री प्रदीक्षा प्रदक्षिणे दृष्ट्वा नरो लभेत् कृष्णं व्रजन्तं दक्षिणामुखं तीर्थयात्राफलं यत् पृथिव्यां समुदाहृतं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं बदर्यां यत्फलं प्रोक्तं दृष्ट्वा नारायणं नरं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं गङ्गाद्वारे कुरुक्षेत्रे स्नानदानेन यत्फलं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं प्रयागे च महामाघ्यां यत्फलं समुदाहृतं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं सालग्रामे महाचैत्यं स्नानदानेन यत्फलं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं महाविधानकार्तिक्यां पुष्करे यत्फलं स्मृतं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं यत्फलं स्नानदानेन गङ्गासागरसङ्गमे दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं ग्रस्ते सूर्ये कुरुक्षेत्रे स्नानदानेन यत्फलं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं गङ्गायां सर्वतीर्थेषु यमुनेषु च भवद्भ्यः सारस्वतेषु तीर्थेषु तथा नेषु सरसु च यत्फलं स्नानदानेन विधिवत् समुदायतं दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखं पुष्करे चास्तीर्थेषु गये चामरकण्टके निषादिषु तीर्थेषु क्षेत्रेष्वायतनेषु च यत्फलं नासानदानेन राहुग्रस्ते दिवाकरे दृष्ट्वा नरो लभेत् कृष्णं तत्फलं दक्षिणामुखम् अथ किं पुनरुक्तेन भाषितेन पुनः पुनः यत्किञ्चित् कथितं चात्र छलं पुण्यस्य कर्मणः वेदशास्त्रे पुराणे च भारते च द्विजोत्तमः धर्मशास्त्रे सुसर्वेषु तथा नेत्र मनीषिभिः दृष्ट्वा नरो लभेत् कृष्णं तत्फलं सहलायुधं सकलं भद्रया सार्धं व्रजन्तं दक्षिणामुखम् इति श्रीमहापुराणे आदिब्राह्मे स्वयंभू ऋषिसंवादे कृष्णस्नानमहात्म्यवर्णनं नाम पञ्चषष्टितमोऽध्यायः श्रीहराय नमः कृष्णाय वासुदेव देवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय हरये परमात्मने परतकृष्णनाशाय गोविन्दाय नमो नमः एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्मापेकं तस्य देवस्य सेवा